श्री गणेश मंत्र ओम गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वयमातुरश्च हेरंब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ओम गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वयमातुरश्च हेरंब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ओम गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वयमातुरश्च हेरंब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वयमातुरश्च हेरंब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वयमातुरश्च हेरंब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वयमातुरश्च हेरंब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वयमातुरश्च हेरंब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वयमातुरश्च हेरंब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वयमातुरश्च हेरंब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वयमातुरश्च हेरंब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वयमातुरश्च हेरंब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वयमातुरश्च हेरंब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वयमातुरश्च हेरंब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वयमातुरश्च हेरंब
एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब
एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब
एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब
एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ओम गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वैमातुरश्च हेरम्ब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ओम गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वैमातुरश्च हेरम्ब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वैमातुरश्च हेरम्ब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वैमातुरश्च हेरम्ब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वैमातुरश्च हेरम्ब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वैमातुरश्च हेरम्ब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वैमातुरश्च हेरम्ब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वैमातुरश्च हेरम्ब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वैमातुरश्च हेरम्ब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वैमातुरश्च हेरम्ब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वैमातुरश्च हेरम्ब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वैमातुरश्च हेरम्ब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लंबतुंडो गजाननः द्वैमातुरश्च हेरम्ब एकदंतो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लंबतुंडो गजाननः
द्वै मातुराश्च हेरम्ब एकदन्तो गणाधिपः विनायकाश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वै मातुराश्च हेरम्ब एकदन्तो गणाधिपः विनायकाश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वै मातुराश्च हेरम्ब एकदन्तो गणाधिपः विनायकाश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वै मातुराश्च हेरम्ब एकदन्तो गणाधिपः विनायकाश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वै मातुराश्च हेरम्ब एकदन्तो गणाधिपः विनायकाश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वै मातुराश्च हेरम्ब एकदन्तो गणाधिपः विनायकाश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वै मातुराश्च हेरम्ब एकदन्तो गणाधिपः विनायकाश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वै मातुराश्च हेरम्ब एकदन्तो गणाधिपः विनायकाश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वै मातुराश्च हेरम्ब एकदन्तो गणाधिपः विनायकाश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वै मातुराश्च हेरम्ब एकदन्तो गणाधिपः विनायकाश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वै मातुराश्च हेरम्ब एकदन्तो गणाधिपः विनायकाश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वै मातुराश्च हेरम्ब एकदन्तो गणाधिपः विनायकाश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वै मातुराश्च हेरम्ब एकदन्तो गणाधिपः विनायकाश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वै मातुराश्च हेरम्ब एकदन्तो गणाधिपः विनायकाश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः
द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः
द्वै मातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वै मातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वै मातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वै मातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वै मातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वै मातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वै मातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वै मातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वै मातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः। ॐ गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वै मातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णा पशुपालो भवात्मजः।